हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 31तमं दिनम्। द्वितीयाध्यायस्य 41तमः श्लोकः। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन, बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम्। अत्र पदच्छेदः। अत्र व्यवसायात्मिका बुद्धिः एका इह कुरु नन्दन, बहुशाखाः हि अनन्ताः च बुद्धयः अव्यवसायिनाम्। अत्र पदपरिचयः। अत्र व्यवसाय इत्यस्य अर्थः हीनार्थे अपि भवति, परन्तु अत्र व्यवसायशब्दस्य अर्थः निश्चितः अथवा निश्चयः इत्यस्मिन् अर्थे अत्र व्यवसायशब्दः। पुनः व्यवसायात्मिका बुद्धिः इत्युक्ते अत्र व्यवसायः एव आत्मा यस्याः सा इति व्यवसायात्मिका इति विग्रहवाक्यम्। व्यवसायात्मिका बुद्धिः अत्र निश्चिता बुद्धिः, तथैव अत्र निश्चय स्वभावा बुद्धिः इति उच्यते। अत्र आत्मा इत्युक्ते निश्चय, व्यवसायः एव आत्मा इत्युक्ते निश्चयः एव स्वभावः यस्याः सा इति निश्चय स्वभावा बुद्धिः। तथैव अत्र व्यवसायः एव आत्मा यस्याः सा इति व्यवसायात्मिका इति उच्यते। पुनः कुरुनन्दन इत्यत्र कुरुणां नन्दनः इति विग्रहः। पुनः बहुशाखाः, अत्र बह्व्यः शाखाः यस्याः सा इति बहुशाखा, एतत् बुद्धेः विशेषणं भवति। बहुशाखाः इति बहुवचनं। पुनः अनन्ताः, न अन्तं विद्यते इति अनन्ता स्त्रीलिङ्गे, पुनः बुद्धेः विशेषणं, बहुवचने अनन्ताः बुद्धयः अव्यवसायिना। अत्र पुनः व्यवसाय न व्यवसायः अव्यवसायः अस्य अस्मिन् वा अस्ति इति अव्यवसायिन्, तस्य षष्ठी बहुवचने अव्यवसायिनाम् इति रूपम्। इत्युक्ते निश्चयः येषां नास्ति ते अव्यवसायिनः भवन्ति। अत्र व्यवसायात्मिका बुद्धिः नाम यस्यां बुद्धौ व्यवसायः निश्चयः अस्ति, सा बुद्धिः व्यवसायात्मिका बुद्धिः। येषां निश्चयः अथवा निश्चयात्मिका बुद्धिः न वर्तते ते अव्यवसायिनः भवन्ति। So those who are not deterministic. अस्तु, एतद् अवगतम् इति मन्ये। इदानीम् अन्वयम् एकवारं पश्यामः। हे कुरुनन्दन, इह इत्यत्र अत्र कर्मयोगे इति अत्र प्रसङ्गे अत्र कर्मयोगे इति अर्थः, अस्मिन् इति अर्थः, अत्र तु कर्मयोगे इति अर्थः। अत्र व्यवसायात्मिका बुद्धिः एका एव। सो अस्तु, व्यवसायात्मिका बुद्धिः इत्यत्र व्यवसायशब्दस्य निश्चयः इति अर्थः। अत्र इदानीम् अस्माकं प्रश्नः स्यात्, कुत्र निश्चयः कृतः अथवा कस्मिन् विषये निश्चयः जातः इति प्रश्नः स्यात्। अत्र यदि एतद् अवगम्यते, एतद् श्लोकः अवगम्यते, सो कस्मिन् विषये निश्चयः कृतः इति पृच्छामश्चेत् अत्र साध्य साधन विषये निश्चयः कृतः इति तत्र तात्पर्यम्। अत्र व्यवसायात्मिका बुद्धिः इत्युक्ते तादृशी बुद्धिः वर्तते यत्र
साध्यसाधनविषयेषु निश्चयः कृतः इति अर्थः अत्र व्यवसायात्मिका बुद्धिः इति चेत् इत्युक्ते अत्र साध्यविषये साध्यः स्पष्टः साधनं स्पष्टम् एतत् यत्र भवति सा बुद्धिः व्यवसायात्मिका बुद्धिः इति उच्यते. So where you have the lakshyam and the marga is clear. So such a buddhi is called व्यवसायात्मिका बुद्धिः. अत्र साध्यं नाम यद् प्राप्तव्यं यद् लक्ष्यमस्ति तत् साध्यं साधनं नाम येन द्वारा तत् करणीयं तत् प्राप्तव्यं तत् साधनं भवति. अतः एतद्द्वयमपि यत्र स्पष्टं भवति तादृशी बुद्धि व्यवसायात्मिका बुद्धिः इति उच्यते. अतः अत्र इह व्यवसायात्मिका बुद्धिः एका इत्युक्ते अत्र एका एव बुद्धिः भवति. we have only one thought. कीदृशं तदपि वर्तते तत्र साध्यस्य स्पष्टता तथा साधनस्य अपि स्पष्टता वर्तते अस्मिन् मार्गे. So there is only one साध्यं, only one साधनं there. So तथा अत्र स्पष्टता विद्यते. इह व्यवसायात्मिका बुद्धिः एका. किन्तु अव्यवसायिनां येषां निश्चयः न जातः तेषां बुद्धयः कथं भवन्ति? अत्र बुद्धयः बहुशाखाः अनन्ताः भवन्ति. प्रथमं तेषां बुद्धिः न भवति, बुद्धयः भवन्ति. They will have multiple thoughts. यतः अव्यवसायिनां साध्यानि अनन्तानि भवन्ति, तेषां साधनानि अपि अनन्तानि भवन्ति. अतः तेषां बुद्धयः एव बह्व्यः भवन्ति. So they will not have single thought because अव्यवसायी नाम येषां निश्चयः न जातः तन्नाम. So here अव्यवसायी means यः सकामधर्मानुष्ठानं करोति सः अव्यवसायी. व्यवसायी नाम यः निष्कामधर्मानुष्ठानं करोति सः व्यवसायी इत्युच्यते. अत्र अव्यवसायिनां बुद्धयः अनन्ताः. They will have endless of mati. That means endless of sadhyam and sadhanam. Sir, endless for them. Because ते सकामधर्मानुष्ठानं कुर्वन्ति. अत्र कामनिवारणार्थं ते सर्वं कुर्वन्ति. पुनः तत्र पश्यामः चेत् यदि एकस्य कामस्य शान्तिं कुर्मः पुनः अपरः कामः जायते. पुनः तस्य शान्तिं यदि कर्तुं प्रभवामः पुनः अपरः कामः जायते. सो एवं कामाः अनन्ताः भवन्ति. सो तत् काम ते कामाः एव तेषां लक्ष्यमपि भवति. पुनः तान् कामान् निवारयितुं पुनः साधनानि अपि बहूनि तेषां भवन्ति. अतः एव अत्र अव्यवसायिनां बुद्धयः अनन्ताः बहुशाखाः. सो एककामनिवारणे पुनः अन्ये कामाः जायन्ते. पुनः तेषां निवारणे पुनः अन्यकामाः जायन्ते इति तत्र तात्पर्यं. पुनः तन्निवारणार्थं ते कार्यं कुर्वन्ति इति तत्र उच्यते. परन्तु व्यवसायात्मिका बुद्धिः येषां वर्तते तन्नाम व्यवसायिनां बुद्धिः एका एव भवति. तेषां लक्ष्यम् एकमेव भवति, एकमेव साध्यं, तत्र एकमेव साधनं च. So it is basically that he is trying to put it is a stress-free life तथा अत्र उच्यते. अस्तु, एकवारं शाङ्करभाष्यं पठामः. अत्र एतद् अवगम्यते इति मन्ये. अत्र प्रथमं सकामधर्मानुष्ठाने लक्ष्यं तु कामनिवारणं. पुनः तत्र चित्तशुद्धिः तद् आनुषङ्गिकं भवति. परन्तु निष्कामधर्मानुष्ठाने चित्तशुद्धिः मुख्यं लक्ष्यं भवति. परन्तु तत्र कामप्राप्तिः कामनिवारणं तत्सर्वं तु आनुषङ्गिकं भवति तत्र. So as the चित्तशुद्धि and the मोक्ष मार्ग becomes the primary one, तेषां बुद्धिः एका एव भवति इति अत्र तात्पर्यम्. अस्तु, कुत्र इदानीं शाङ्करभाष्यं पश्यामः चेत् व्यवसायात्मिका निश्चयस्वभावा
एका एव बुद्धिः इत्युक्ते इतर-विपरीत-बुद्धिशाखाभेदस्य बाधिका. So this one buddhi can actually destroy all other buddhis. So itara-viparita-buddhi. So it can kill all other buddhis which lead to the other directions. So itara-viparita-buddhishakabhedasya badhika iyam eka vyavasayatmika buddhihi nischaya-स्वभावा बुद्धिः भवति. पुनः किमर्थं तथा एषा बुद्धिः भवति इति पृच्छामः चेत् सम्यक् प्रमाणजनितत्वात्. इह श्रेयोमार्गे, अस्मिन् श्रेयमार्गे, कर्मयोगमार्गे इयम् एका बुद्धिः अन्यासां सर्वासां विपरीतबुद्धीनां बाधिका भवति. किमर्थं? सम्यक् प्रमाणजनितत्वात्. इत्युक्ते सम्यक् अत्र शास्त्रेण ज्ञातत्वात्, सम्यक् शास्त्रेण ज्ञातत्वात् इयं बुद्धिः अन्यासाम् अथवा अन्यस्य भेदस्य बाधिका भवति इति अत्र उच्यते. हे कुरुनन्दन, याः पुनः इतराः विपरीतबुद्धयः यासां शाख अभेदप्रचारवशात् अनन्तः अपारः अनुपरतः संसारः नित्यप्रततः विस्तीर्णो भवति. So he is writing to the other part. So अन्यत्र किं भवति? अन्यत्र तद् अपारः भवति, अनन्तः भवति, अत्र संसारः भवति. यत् सर्वं तत्र उच्यते. नित्यप्रततः विस्तीर्णः अपि भवति तत्र अस्तु. पुनः प्रमाणजनितविवेकबुद्धिनिमित्तवशाच्च उपरतासु अनन्तभेदबुद्धिषु संसारः अपि उपरमते. ताः बुद्ध्यः बहुशाखाः, बह्व्यः शाखाः यासां ताः बहुशाखाः, बहुभेदाः इत्यर्थः. सो यत्र अन्यत्र सकामदृष्ट्या यत् क्रियते तत् पुनः संसाराय एव कल्पते. पुनः तत्र बुद्धयः अपि बहुशाखाः भवन्ति, बह्व्यः शाखाः भवन्ति, बहुशाखाः भवन्ति इत्युक्ते बहुभेदाः भवन्ति. अत्र प्रतिशाखाभेदेन हि अनन्ताश्च बुद्धयः अवगम्यते इति मन्ये. So it's endless. In every bheda you will have endless thoughts. पुनः केषाम् अव्यवसायिनां प्रमाणजनितविवेकबुद्धिरहितानाम् इति अर्थः. इत्युक्ते केषाम् एतादृशं भवति, अव्यवसायिनाम् एतादृशं भवति, तदपि प्रमाणजनितविवेकबुद्धिरहितानाम् इत्यर्थः. इत्युक्ते येषां शास्त्रजनितविवेकबुद्धिः नास्ति तेषाम्. इत्युक्ते ये सम्पूर्णं शास्त्रं न जानन्ति तेषां बुद्धिः एका न भवति, अनन्ताः भवन्ति, तथा बहुशाखाः च तेषां बुद्धयः भवन्ति इति अत्र उच्यते. So this is the keyword here. So प्रमाणजनितविवेक बुद्धिरहितत्वं तत्र वर्तते इति ज्ञातव्यं. So येषां व्यवसायात्मिका बुद्धिः नास्ति ते. So this is a continuation for the next shloka. So the short thing here is ये निष्कामधर्मानुष्ठानं कुर्वन्ति तेषां बुद्धिः एका एव भवति. तन्नाम एकमेव साध्यम्, एकमेव साधनम् इति. पुनः ये सकामधर्मानुष्ठानं कुर्वन्ति तेषां बुद्धयः अनन्ताः, बहुशाखाः च भवन्ति इति ज्ञातव्यम्. That is all for today. Thank you all for watching this video online. If you have any questions or suggestions, please post them on the comment section below. And if you like this video, please like and share this video with others. Dhanyavadah. Vayam punah milishyamah.